प्रसन्नसाहिनेः नमो यं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैः श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यं ॐ तत्सर्वं ॐ तत्पुरो नमः। अन्तश्चरदबुधे गुहायां विश्वमूर्तिः त्वं यज्ञस्तं वट्कारस्तं रुद्रस्तं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वं तदापापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सर्वम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोपतिर्ब्रह्मा शिवो मे सुधा शिवों तत्पुरुषात्महे महादेवाय महे तन्नोर्त्रिप्रदयात्। वारणास्यां भैरवाख्यां संसारभयनाशनं पूर्वजन्मकृतं पापं स्मरणेन विनश्यति। काशीक्षेत्रनिवाहं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्या एकबिल्वं समार्पणम्। ॐ कालभैरवाय नमः।